नमस्कारः। अद्य भारत सर्वकारस्य मानव संसाधन विकास मंत्रालयेन प्रायोजितायां ई स्नातकोत्तर पाठशालायां भवतां समेषां छात्राणां मित्राणां च हृदयेन स्वागतं व्याहरामि। अयभो मित्राणि छात्राश्च, अद्यतनीयः यः खलु पाठः वर्तते द्वादशः पाठः परिलेख वर्णनम्, एवञ्च यत् खलु पत्रं निर्धारितं वर्तते तद् वर्तते चतुर्दश पत्रं सिद्धान्त तत्त्ववेकाख्यः। इति पत्रम् अधिकृत्य स्वकीयमतं वा आचार्य कमलाकरस्य मतमपि अत्र स्फोटयामि। वस्तुतः पाठस्यास्य अध्ययनात् पूर्वं पाठस्य यानि च मुख्योद्देश्यानि सन्ति तेषां वर्णनम् अत्र मया क्रियते। प्रथमं तावत् यत् खलु उद्देश्यं वर्तते परिलेखविषये भाट्टमतानां ज्ञानं सारल्येन करिष्यति छात्रः। तदनन्तरं सूर्यग्रहणस्य परिलेखे तस्य स्वरूपः सारल्येन ज्ञास्यति। तदनन्तरं यत् खलु अपरम् उद्देश्यं वर्तते तृतीयोद्देश्यं यत् सूर्यग्रहणे तद्विषयकवैशिष्ट्यस्वरूपज्ञानं च कर्तुं समर्थः भविष्यति। अनेनैव प्रकारेण यत् खलु मुख्योद्देश्यप्रक्रमे अन्तिमम् उद्देश्यम् अर्थात् चतुर्थम् उद्देश्यं वर्तते सूर्यग्रहणे तस्य ज्ञाने तद्विषयकगणनायां दक्षता आगमिष्यति। अयि भो मित्राणि, पाठेऽस्मिन् के विषयाः वर्णिताः सन्ति एतेषां विषयाणां चर्चा अत्र संक्षेपेण मया क्रियते। अस्मिन् पाठे प्रथमतः सूर्यग्रहणे तस्य तात्कालिकघटनाक्रमसापेक्षं मानचित्रनिर्माणार्थं बलनानयनं निवेशितम् अस्ति। बलनद्वारा परिलेखतः रविग्रहणस्य कृत्स्नं घटनाक्रमं यथा आकाशे दृश्यते तथैव निरूपयितुं शक्यते। तत्र तावत् स्वरूपकथने वलनवासना इहाद्यैर्वलनद्वारा तदुक्तं परिलेखतः इत्यादिना प्रकारेण अत्र पाठेऽस्मिन् निवेशितं वर्तते। एतदग्रे सिद्धान्तशिरोमणौ भास्कराचार्युक्त वलनवासना तत्स्वरूपविषयोपस्थापनं गोलसन्ध्यतिरिक्ते तु इत्यनेन प्रकारेण कृतं वर्तते। एतदनन्तरं द्युज्याग्रियायनवलनद्वारा उत्क्रमज्या आनीत वलनस्य भास्करकृत्खण्डनं द्युज्यावृत्तापवृत्तैके न्यसेद्वारविमण्डलम् इति प्रकारेण निवेशितं वर्तते। एतदग्रिमप्रकरणे किं वर्तते? तदसच्च यतोर्कस्य बिम्बे इत्यनेन प्रकारेण इत्यस्मिन् सूत्रे यथा वर्णितं वर्तते अत्र भास्करमतस्य खण्डनमपि समुपस्थापितं वर्तते पाठेऽस्मिन्। अतः परं भास्करमतेन पूर्वं मानैक्यार्धवृत्ते एवानितं ततस्त्रिज्यावृत्ते इत्याशय मत्वा भवृत्तसमवृत्तैक्याद् भवृत्तेऽथ त्रिभेन्तरे इत्यादिना यत्तन्मतं खण्डितं तदपि अत्र दत्तमस्ति। एतदग्रे न तच्चन्द्रग्रहे योग्यं कथमिति प्रकारेण चन्द्रग्रहणे तस्य अयोग्यत्वं प्रदर्शितोऽस्ति। एतदग्रिमे किं वर्णितं वर्तते? मुनिस्वरूपवलनवासना सपातेन्दुकोटिजकाचन्द्रमाणोत्क्रमज्यो इत्यादि प्रकारेण तस्यापि चर्चा अत्र पाठेऽस्मिन् वर्तते। अतः परं किं वर्तते? पाताढ्यचन्द्रायरदिक्च तेषाम् इत्यनेन प्रकारेण तथा च यथा सूत्रमपि प्रतिपादितं वर्तते क्रान्तिमण्डलदिशः समवृत्तो एवं च विमण्डलदिशः समवृत्तदिग्भ्यो इत्यादिना तस्य युक्तियुक्तत्वेन प्रतिपादितं वर्तते। अस्मिन्नेव पाठे वा पाठस्यान्ते किं वर्णितं वर्तते यत् समस्थले संस्कृतबिन्दुतो यद् इत्यादि प्रकारेण भट्टोक्तपरिलेखवर्णनं पाठेऽस्मिन् निवेशितमस्ति। एतदनन्तरं चन्द्रग्रहणे कथं सरस्य दिग्व्यत्ययः तत्कारणं किं वर्तते? सूर्याचन्द्रः श्वेषु दिक्स्थो यतः स्यात् यथा कमलाकरेण प्रोक्तं वर्तते तस्यापि वर्णनम् अस्मिन् पाठे भविष्यति। एतदग्रे स्पर्शमोक्षसमये वलनाग्रे इत्यादि प्रकारेण मानैक्यखण्डव्यासार्धवृत्तकरणकारणं किं वर्तते एतस्यापि चर्चा वर्तते। अनेन प्रकारेण अस्मिन् पाठे बहुविधविषयाः सन्ति येषां रहस्योद्घाटनं भविष्यति। वस्तुतः पाठस्यास्य वर्णनात् पूर्वं पाठे यानि च पारिभाषिकपदानि सन्ति तेषां चर्चा मया अत्र संक्षेपेण क्रियते। यत् खलु प्रथमं पदं वर्तते वलनं, यथा वयं जानीमः यत् वलसञ्चलने धातुत्वात् वलन शब्दस्योत्पत्तिर्जायते। वलनम् इत्युक्ते चलनं। वलनस्यापि भेदद्वयं प्राप्यते यत् आयनवलनं तदनन्तरम् आक्षवलनं च। एतदनन्तरं परिलेखः इत्यस्यापि चर्चा वर्तते। तदनन्तरं वर्तते चन्द्रग्रहणं, तदनन्तरं वर्तते सूर्यग्रहणम् एवं च विक्षेपमण्डलं। वस्तुतः एतानि पदानि एव सर्वे जानन्ति एव, अत्र नास्ति वर्णनस्य आवश्यकता। पाठस्य
चेत सम्यक्तया ज्ञानस्य वा पाठे के विषयाः वर्णिताः सन्ति चेत् एतस्य इच्छा वर्तते तदा वृत्तचित्रमाध्यमेन वयम् अस्य अध्ययनं कुर्मः. पश्यन्तु अत्र वलनं तदवलनं यत् आयनवलनं तदनन्तरम् आक्षवलन भेदात् भेदद्वयं वर्णितं वर्तते. अस्योपयोगः किं वर्तते कथयति आचार्य कमलाकर वा सूर्यसिद्धान्तेपि वर्णितं वर्तते यत् छिद्यन्ते भिद्यन्ते गोलविषयकाः संशयाः अनेन इति छेद्यकः. अतः छेद्यकनिर्माणे वस्तुतः वलनस्य आवश्यकता भवति. अथात्र तावत् परिलेखं नाम रविचन्द्रयोः ग्रहणकालिकं दृष्टान्तरूपमानचित्रम्. एतन्मानचित्रनिर्माणे सर रविचन्द्रयोर्बिम्बे तु पूर्वप्रकरणवर्णितविविधानि साध्यानि भवन्ति. परन्तु माणिक्यार्धमण्डले ग्रहणकालवास्तव्याकाश दृश्यग्रहणस्यानुपम रविबिम्बैः सह चन्द्रबिम्बस्य स्पर्श सम्मिलन उन्मिलन मध्य मोक्षस्य च यथा स्थिति निरूपणार्थं वलनस्य नयनं परमावश्यकं वर्तते. बलनं नाम आयनाक्षवशात् ग्राहकबिम्बस्य दक्षिणोत्तर सञ्चलनं. तत्तु द्विविधं प्रथमम् आक्षवलनं द्वितीयम् आयनं बलनं च. उभयोः धनर्णसंस्कारेण च यद्धनं धनर्णान्तरम् उपलभ्यते तत् स्फुटवलनमिति भवति इति सर्वे जानन्ति एव. अत्र प्रथमं तावत् अत्र वलनस्य चर्चा मया क्रियते. पाठेपि आचार्यकमलाकरोक्त वलनसाधनस्य चर्चा वर्तते. शृण्वन्तु अत्र अवधानतया. इहाद्यैर्वलनद्वारा तदुक्तं परिलेखतः आयनं चाक्षयं चोक्तं वलनद्वितयं तुतैः. पुनः कथयति अत्र आचार्यकमलाकरः. रविचिह्ना त्रिभे वृत्तं त्रिज्यायात कुजाभिधं विश्वत्क्रान्तिवृत्तान्तः तद्धृतेन अन्तरमायनं विश्वत्समवृत्तान्तः तद्धृतौ चाक्षजं तथा भवृत्तसमवृत्तान्तः तद्धृतौ वलनं स्फुटम्. अत्र अस्मिन् प्रसङ्गे कथयति कमलाकरः परिलेखतः आद्यैः पूर्वाचार्यैः वलनद्वारा यथा उक्तं तैः तु आयनम् आक्षजं च वलनद्वितीयम् अर्थात् द्विविधं वलनमुक्तम्. अर्थात् स्पर्शदिशा निरूपणार्थं यथा पूर्वापरदिशः कियद् अंशान्तरे सौम्ययाम्ये विभागे स्पर्शमोक्षौ भविष्यत इत्यर्थः तदनन्तररूपम् स्पष्टवलनस्य कृत्स्नस्यैक एतद् आनयनं वस्तुतः प्रयासदर्शनात् किं भवति यत् लाघवार्थम् आयनाक्षसंज्ञकखण्डद्वयस्य आनयनं विधाय तत्संस्कारेण स्पष्टवलनं प्राचीनाचार्यैः साधितम्. तत्र रविचिह्नात् नाम किं वर्णितं वर्तते यत् स्वकक्षास्थित रविग्रहस्थानात् त्रिज्य अर्थात् त्रिभेराशि त्र्यान्तरे वृत्तं कार्यं तत्कुजाभिधं नाम तद्वृत्तं ग्रहक्षितिजवृत्तं. तस्मिन् ग्रहक्षितिजवृत्ते विश्वत्क्रान्तिवृत्तान्त अन्तरम् आयनं बलनं भवति तथा तद्धृतौ च विश्ववत्समवृत्तान्तः आक्षजं बलनं स्यात् एवं तद्धृतौ भवृत्तसमवृत्तान्तः स्फुटं बलनम् इति सिद्धं वर्तते क्षेत्रदर्शनात्. अत्र ग्रहस्थानात् नवत्यंशव्यासार्धवृत्तं ग्रहक्षितिसंज्ञकं तत्र ग्रहपूर्वापरक्रान्तिवृत्तान्तरम् स्फुटबलनं तत्र तु पूर्वापरनाडीवृत्तान्तर्मितं ग्रहक्षितिजे आक्षजं बलनं भवति तथा नाडीवृत्तक्रान्तिवृत्तान्तरमितं तत्रैव आयनं बलनं भवति इति अस्पष्टं वर्तते. अत्र यथा भास्करेण वलनस्य चर्चा कृतं वर्तते पुनः आक्षिपति कमलाकरः किं कथयति शृण्वन्तु. गोलसन्ध्यतिरिक्ते तु विश्वन्मण्डलेन चेत् यत्रार्कबिम्बसम्बन्धो नैव तत् कथयति यत् नैव तत्रायनं कथम् इत्याशङ्कां निराकर्तुं चैकवाक्यत योदितम् अपूर्वं भास्कर आचार्यै एवं स्वयं शिरोमणौ. अस्मिन् सूत्रे अस्मिन् श्लोके कथयति आचार्य कमलाकरः गोलसन्ध्यतिरिक्तो नाम नाडीक्रान्तिवृत्तयोः सम्पातात् विभिन्ने स्थले यत्र अर्कबिम्बसम्बन्धो नाम रविबिम्बस्थितिसम्बन्धो न चेत् तदा तत्रानयनं बलनं कथम् नैवेति आशङ्कां निराकर्तुं भास्कराचार्यैः स्वकीयसिद्धान्तशिरोमणौ एवं च अपूर्वम् एकवाक्यतया कथितम्. अपूर्वं नाम स्वनिर्मितं नवीनं नाडसमिति भावः इति. पुनः अग्रिमे पङ्क्तौ भास्करोक्तं द्विज्याग्रीयवलनद्वारा तत्खण्डनं करोति आचार्य कमलाकरः. कथयति यत् अस्मिन् प्रसङ्गे द्विज्यावृत्तापवृत्तैक्ये न्यसेद्वारविमण्डलं बिम्बाग्रे वलनं यत् स्यादनन्तरं वृत्तयोस्तयोः बिम्बान्तबिम्बमध्योत्थ क्रान्तिमौर्व्योस्तदन्तरम् अर्कभो पुनः कथयति किं शृण्वन्तु. अर्कदौर्भोग्यखण्डघनं बिम्बार्धं त्वस्तदस् तदस्रहृत्
पुनः कथयति अग्रे अग्रिमे पंक्तौ यत् जिनज्जाघ्नं त्रिजीवाप्तं एवं स्यादनन्तरं हितं बिम्बार्ध हृतस्त्रिभज्जाघ्नः एवं त्रिज्यागतं भवेत्। अनेन प्रकारेण अत्र आचार्य कमलाकरः कथयति अस्मिन् श्लोके यत् अस्य श्लोकस्य किं स्वरूपं वर्तते शृण्वन्तु। अथ रविमण्डलम् इत्युक्ते रविबिम्बं द्विज्यावृत्तापवृत्तैकेनां द्विज्यावृत्त उपवृत्तनाम क्रांतिवृत्त संपातो न्यसेत् तयोः वृत्तयोः यदंतरं बिंबाग्रे स्यात् तदेव बलनं भवति। अथ ततनाम बलनम बिंबांतर बिंब मध्योत्थनाम बिंब परिधि प्रांत बिंब केन्द्रोत्पन्न क्रांतिमौर्व्योः अंतरं भवति। अत्र बिम्बार्धम अर्कदोर भोग्य खंडगनम नाम रवि भुजज्ञानयने यत भोग्य खंडम तेन गुण्यम पुनः कथयति तत्व दस्र हृत् अर्थात तत्व दस्र नाम पंचविंशत्युत्तर द्विशतेन भाज्यम यत् फलम तत् जिनज्ञानम नाम परम क्रांति गुणितम त्रिज्याप्तम अर्थात त्रिज्या भाज्यम कार्यम एवं ही यत् फलम उत्पद्यते तद अंतरम नाम बिंब प्रांत बिंब केन्द्रोत्पन्न क्रांति ज्योः अंतरम स्यात्। एवं वैपरीत्येन बिम्बार्धहृत त्रिज्यागनं कृते सति त्रिज्यागतं नाम त्रिज्यावृत्तियं भवेत्। अथ गुणहारकरूप किं भवति यत् बिम्बार्धत्रिज्यानाशे कृते सति तत्त्वासि भाजितं यत् भोग्यखण्डं जिनांसज्ज्यागुणितम् इति लभ्यते। अथवा पुनः किं क्रियते सत्रिभारकात् नाम राशित्रयतात् सूर्यात् अर्थात् किं क्रियते यत् सत्रिभ सूर्यात् क्रमक्रांते अर्थात क्रमजीव क्रांतिज्याकरणेन तत्तुल्यांतरं क्रांतिज्यांतरं बलनं जायते। अतः हे बालिशः बालिशनामा गणकः इदं बलनानयनं क्रमक्रांते हे क्रमजैव क्रांति क्रांत्यानयनं वीक्ष्य इत्युक्ते अवलोक्य भ्रांतिम अर्थात स्वबुद्धि भ्रमं त्यज्य अर्थात दूरी करोतु। अत्र किं स्वरूपं वर्तते किं वैशिष्ट्यं वर्तते आचार्य कमलाकरस्य पश्यन्तु चित्रमिदं। अत्र अस्मिन् चित्रे आचार्य कमलाकरः कथयति स्वकीय ग्रन्थे सिद्धांत तत्त्वविवेके यत् गो व य इत्युक्ते क्रांतिवृत्तं वर्तते। अस्मिन्नेव चित्रे व इत्युक्ते बिम्बकेन्द्रं वर्तते वल इत्युक्ते केंद्रिक भुजज्या वर्तते व त अत्र स्पर्श रेखा व बिंदुतः कृतम अस्ति व त अ इत्युक्ते बिम्बार्धम वर्तते अप इत्युक्ते बिंब प्रांतीय भुजज्या वर्तते व न इत्युक्ते कोटि रेखा अ न इत्युक्ते भुजज्यांतरम व त इत्युक्ते पंचविंशत अधिक द्विशतम एवं च तर इत्युक्ते भोग्य खंडम वर्णितम वर्तते। अनेनैव प्रकारेण अत्र कोण ल व न इत्युक्ते नवत्यंशः वर्तते कोण क व अ अत्र उभयत्र क व न कोण धनेन कोण न व अ ग्रहकोट्यंशाः आगच्छन्ति। अनेन प्रकारेण अस्य स्वरूपं यथा व्यावर्णितं वर्तते तस्य चर्चा मया क्रियते श्रुण्वन्तु। अतएव प्रदर्शित एतत् युक्त्या बिंब केंद्रिक क्रांतिज्या तद्ध्रुवप्रोत स्पर्श रेखोत्पन्न कोणो द्विज्याचापान समः तत्समः एव पूर्व कोटिकरणोत्पन्न कोणो अर्थात द्विज्याचापमितः सिद्धः। तत्र त्रिभुजे कोणानुपातेन क्रांतिज्यानन्तरं तु द्विज्या परिणतं बिम्बयाग्रीयवलनज्या समं भवति। अतः कथयति आचार्य कमलाकरः पादोपपन्नम् अर्थात् अत्र इत्यस्य पदस्य का उक्तिः वर्तते वा किं स्वरूपं वर्तते तस्यापि चर्चा मया अत्र कृते क्रियते। तयोः वृत्तयोः द्विज्यावृत्त क्रांतिवृत्तयोः स्पर्शरेखयोः बिम्बाग्रे यदन्तरं तदबिम्बीय बिम्बियाग्रियं बलनं यः सकरणः वर्तते तथा च बिम्बान्तबिम्बीय मध्योत्क्रान्तिज्ययोः अन्तरं तु द्विज्याग्रियम् आयनं बलनं वर्तते। अतः अर्क सूर्यस्य अर्थात सूर्यस्य भुजस्य भोग्यखण्डम् इत्यादिना दुर्ज्यान्तरम् इत्युक्ते किं दुर्ज्यान्तरं किं केन प्रकारेण समायाति चेत् भोग्यखण्डे बिम्बीयव्यासदलेन सङ्गुण्य पञ्चविंशत् अधिक द्विशतेन भाज्यते तदा दुर्ज्यान्तरस्य मानं समायाति। अथ भुजज्यानन्तरं कर्णस्य क्रांतिज्यानन्तरं भुजः बिम्बकेन्द्रात् क्रांतिज्यामूलान्तरं यावद् अहोरात्रवृत्तभूतलगतं कोटिः वर्तते अत्रापि कर्णकोट्योरुत्पन्नकोणस्य जिनात् समत्वात् अनुपातेन एतेषां संसाधनं क्रियते। पुनः अग्रिमे किं भवति शृण्वन्तु। अत्र भास्करमतस्य खण्डनं करोति आचार्य कमलाकरः तदसच्च यतोर्कस्य बिम्बे चायन संधिगे बिम्बांत बिम्ब मध्योत्थ क्रांत्योरंतर संभवः तथा चायन संधेः प्राग् बिम्बाभ्यंतरे स्थले रवि बिम्बेंतराभावे दृष्टः सद्गोल रीतितः।
पुनः अग्रिमे पंक्तौ कथयति अभावे च भवेद् भावः त्वभावः संभवस्थले इति तद्व्यभिचारेण तद्रित्या अनयनं कथम् इति। अर्थात यतः अयन संधिगे अर्कस्य बिम्बे सति बिम्बांत बिम्ब मध्योत्क्रान्तयोः अंतर असंभव वर्तते तत्र च वलनमपि असतः वर्तते तथा च अयन संधेः प्राक् बिम्बान् बिम्बाभ्यंसान्तरीणां रवि बिम्ब चतुर्थांशे स्थले रवि बिम्बे सति सद्गोलरीतितः अंतराभाव दृष्टः। अतः अभावे च भाव संभव असंभव स्थले तु अभाव इति तद्व्यभिचारेण नाम भास्कर प्रदर्शित व्यभिचारेण तद्रित्य आनयनम वलनानयनम कथम युक्ति युक्तम इति। अत्र का वासना वर्तते शृण्वन्तु। यतो अयन स्थान स्थिते रवि बिंब केन्द्रे बिंब मध्यस्य क्रांतिज्या जिनज्या समा बिंबाग्रिया क्रांतिज्या तु तदल्प अतः तयोरंतरे कृते सति क्रांतिज्यांतरम उत्पद्यते तद्वसेन तन्मते वलन संभव अर्थात वलनस्य अभाव स्थले वलन सद्भाव दृष्टः वर्तते। अथ च अयन संधेः प्राक् पृष्ठतो अर्थात गोल संधे विमुखं बिंब चतुर्थांशान्तरे स्थले अर्थात बिंब चतुर्थांशेन नवत्यंश समय सायन सूर्य भुजांशे रवि बिंबे सति सद्गोल रीतितः बिंब मध्य बिंब प्रांत गतैक अहोरात्र वृत्तत्वात् क्रांतयोः अभावो अत एव अत्र वलन संभव जातः। कथम परंतु अयन संधि भिन्न स्थले वलन सद्भाव सर्वैरपि ज्ञायते। अतो भावस्थलोपि अभावदिष्टः इति तन्मते प्रदर्शितेन व्यभिचारेण तद्रित्या वलनानयनं कथम युक्ति युक्तम इति भट्टोक्त श्लोकानुसारिणी अत्र व्याख्या केन प्रकारेण वर्तते शृण्वन्तु। भास्करस्य मतस्य खंडनं करोति आचार्य कमलाकरः स्वकीय श्लोकानुसारेण। कथयति कमलाकरः भोग्यानुपातज स्थूल ज्ञान्तरुक्तमपि ध्रुवं तदुक्त बिंब मध्यान्तात् पमज्यान्तरजं नहि बिंबांत बिंब मध्योत्थ क्रांतिज्यान्तरमादृतं बिंबान्ते वलनं तस्मात् ग्रहभूजेनुपातकः। पुनः कथयति पूर्वापरस्य बिंबान्ता पमज्यान्तरभेदतः विभिन्ने बलने स्याताम् अभिन्नेऽप्यत्र तन्मते। अर्थात भोग्यानुपात जनितेन स्थूल ज्यांतरेण उक्तम तदुक्तम बिंब मध्य क्रांति ज्यांतरजम ध्रुवम नहीं भवति बिंबांते तु बिंबांत बिंब मध्योत्थ क्रांति ज्यांतरमेव वलनम अंगीकृतम तस्मात् अनुपातेन ग्रह त्रिज्यावृत्ते साधितं वस्तुतः प्रथमं ग्रह त्रिज्यावृत्ते वलनं प्रसाद्य ततो अनुपातेन माणिक्यार्धवृत्ते वा बिंब मंडले आनेतव्यम्। बिंबांत अपमज्यांतर भेदतः पूर्वापरस्य वलने विभिन्ने अत्र तन्मते अभिन्नेपि वलने स्याताम् अनेन प्रकारेण अत्र कथयति कमलाकरः यत् भास्करेण पूर्वं माणिक्यार्धवृत्ते एवानितं ततः त्रिज्यावृत्ते इत्याशयं मत्वा वक्ष्यमाण श्लोक हि तन्मतं खण्डयति कमलाकरः। पुनः कथयति किं शृण्वन्तु भवृत्त समवृत्त इत्याद भवृत्तेथ त्रिभेन्तरे संस्थिते रविबिम्बस्य केन्द्रे तत्रत्य वृत्तयोः भेदादनल्पकं च स्याद् कथयति यत् आद्यदामान्यैक्यखण्डकं तन्मानखण्डयोगेन रविबिम्बीयकेन्द्रतः गोलोपरि लिखेद्वृत्तं तद्वृत्ते क्रान्तिमण्डलात् भिन्नप्रदेशसंस्थं च दृश्यते सममण्डलम्। पुनः अग्रिमे पङ्क्तौ कथयति बिम्बीयचितिजे शून्य माद्युक्त्या वलनं स्फुटं तद्वसान्मानयोगार्थं मण्डलेऽप्यत्र खं भवेत्। पुनः कथयति यत् आचार्य कमलाकरः आक्षिपति उचितं तत्कथं भवेत् समवृत्ता समवृत्तापवृत्तयोः अतो अर्कस्य कुजे लग्नं भवृत्तं च समाभिधम्। इत्यनेन प्रकारेण बहुषु श्लोकेषु अत्र आचार्य कमलाकरः भास्करमतस्य खण्डनं करोति इति अस्पष्टतया कथयति यत् भवृत्त समवृत्त इत्यात्रिभ्यन्तरे नाम नवत्यंशे अन्तरे भवृत्ते रविबिम्बस्य केन्द्रे संस्थिते सति तत्रत्य वृत्तयोः भेदान् अन्तरकम् अनल्पकं परमं तदा यदा मानैके खण्डं स्यात् तदा रविबिम्बीय केन्द्रतः तन्मान खण्डयोगेन गोलोपरि अस्य वर्णनं करोति अत्र आचार्य कमलाकरः। शृण्वन्तु अवधानतया तदवृत्ते शममण्डलं क्रांतिमण्डलात् भिन्नप्रदेशसंस्थं नाम बहिःस्थितं च दृश्यते परन्तु आद्योक्त्या बिम्बीयच्छितिजेनां ग्रहत्रिज्यावृत्ते अस्फुटं वलनं शून्यमितं भवति अतः तद्वशात् मानयोगार्धमण्डलेऽपि शून्यं वलनम् इदम् उचितमेव उक्तम् आचार्य कमलाकरेण।
समवृत्तोपवृत्तयोः भेदात् तत् वलनसद्भावत्वं कथम् उचितम् अतः शमाभिदं समसंज्ञकं भाववृत्तं च अर्कस्याकुजे रविक्षितिजे यत्र लगनं तस्मात् रवेः केन्द्रं यावद् वृत्तं नयेत् अथ तत च मानैकखण्डवृत्ते तु यत्र स्पृष्टं भवेत् तद्दिग्भवं चिह्नं मत्वा ततः वलनं स्वीकृतं तत् रविकेन्द्रतः कल्पितं सूत्रं च वलनाख्यं स्यात् परिलेखतः यत्कृतम् इत्थं तत् अर्कग्रहे सूर्यग्रहणे युक्तं भवति क्रान्तिवृत्तपूर्वापरवृत्तयोः शम्पातात् नवत्यंशेन यद्वृत्तं तत् परम् अस्पष्टवलनं वृत्तं भवति तद्यत्र तत् पुरस्ताद् भवृत्ते लग्नं तत्र चेत् बिम्बकेन्द्रं स्यात् तदा तत्र तत्रत्यवृत्तयोः किन्तु दिज्यावृत्तापवृत्तयोः भेदान्तरात् अनल्पकं परमं तदन्तरं स्यात् तत् यदा मानैक्यखण्डं स्यात् तदा तत्रस्थरविकेन्द्रतो मानैक्यार्थेन यद्वृत्तं तद्वृत्ते क्रान्तिवृत्तात् भिन्नप्रदेशसंस्थम् अर्थात् बहिः स्थितं सममण्डलं दृश्यते अर्थात् तदवृत्तयोः पृथकस्थात् वननोपपत्तिः परन्तु ग्रहत्रिज्यावृत्ते तदानीयम् आद्योक्त्या षम्मण्डलापममण्डलप्राच्योः एकत्र गतत्वात् अस्पष्टवलनं शून्यमितं भवति तदवसात् मानैक्यार्धवृत्तेऽपि तत् शून्यमितं स्यात् इदमेव उचितमेव कथितं परन्तु अत्र न्यस्येद वा रविमण्डलम् इत्यनेन तदवृत्तयोर्भिन्नत्वात् तत् किन्तु वलनसद्भावत्वं कथमुचितम् अतो ग्रहत्रिज्यावृत्ते यत्र यत्र लग्नं तत्र तत्र रविकेन्द्रप्रोतवृत्तं कृतं शतनयोः मानैक्यार्धवृत्ते यदन्तरं तद्वास्तवम् अस्पष्टवलनं भवति पुनः चन्द्रग्रहणे अयोग्यत्वं केन प्रकारेण भवति इति कथयति आचार्य कमलाकरः न तत् न चन्द्र पुनः किं कथयति शृण्वन्तु न तच्चन्द्रग्रहे योग्यं कथं चेत् शृणु तर्हि तत् अर्कग्रहे भवृत्तं यद् वलनाख्यं तदेव हि शरसत्ते न तच्चन्द्रः ग्रहे शून्ये विधो शरे वलनाख्ये भवृत्तेऽपि न हि तद्धि विमण्डलम् चन्द्रमण्डलसंस्थानं योग्यं येन तदा भवेत् अस्मिन् प्रकरणे किं कथयति आचार्यकमलाकरः शृण्वन्तु अस्पष्टवलनं नाम पूर्वापरवृत्ताद्यवतान्तरेण अपमवृत्तमस्ति ग्रहक्षितिजे अतः परिलेखे तु पूर्वं ग्राह्यार्थसूत्रेण विधाय वृत्तं यथा आचार्यभास्करेण उक्तं वर्तते तदवद् अत्रापि सूर्यग्रहणे सूर्यस्यैव ग्राह्यबिम्बत्वात् तस्य भाववृत्ते एव स्थितत्वात् लघुखण्डस्य किं भवति यत् लघुखण्डवृत्ते पूर्वापरवृत्त वृत्तात् यथा वलनदानेन तन्मानैकखण्डवृत्तापमवृत्तसम्पातसंज्ञानं युक्तमेव जातं परन्तु चन्द्रग्रहणे चेत् चन्द्रस्य सरत्वं तदा विमण्डले तस्य गतत्वात् तदबिम्बीयपूर्वापरतः तदबिम्बीयक्रान्तिवृत्तयोः अन्तरमितम् अस्पष्टवलनदानेन वास्तवक्रान्तिवृत्तस्य मानैक्यार्धवृत्तस्य च योगचिह्नज्ञानं कथमपि न भवति यदा चन्द्रस्य सराभावः तदा तु भवृत्ते एव तत् स्थितेः वलनदानात् क्रान्तिवृत्तस्य ज्ञानं भवति येन तदा चन्द्रग्रहणे किं भवति चन्द्रमण्डलस्थानयोग्यं भवेत् तदेव कथयति आचार्यकमलाकरः यत् भवृत्तचन्द्रभोगात्तु त्रिभेत् यद्वलनं कुजे ततोऽनुपाततश्चन्द्र बिम्बे मध्योत्थमण्डले मानयोगार्ध जेतैश्च कृतं दत्तं च तत्कथं वलनाग्रसूत्रं यत्तद् भ्रान्तैश्च विमण्डलम् अनेन प्रकारेण अस्मिन्नेव श्लोके कथयति आचार्यकमलाकरः किं यत् भवृत्तेनां क्रान्तिवृत्ते चन्द्रभोगात् अर्थात् यत्र चन्द्रस्य स्थानं ततो त्रिभे राशित्रये कुजोनां ग्रहत्रिज्यावृत्ते यद्वलनं ततः अनुपाततः मध्योत्थमण्डले चन्द्रबिम्बे चन्द्रस्थानीयबिम्बे तद्दानयोग्यं जातम् नहि मानैक्यार्धवृत्ते तत् अत्र तु तदेव मानैक्यार्धवृत्ते कथं दत्तं तथा दत्तमपि वलनसूत्रं विमण्डलं मत्वा ततो भुजरूपः शरो दत्तः कुम्भकेन्द्रज्ञानाय इति कथं परम् एतद् बाधितमस्ति यतः क्रान्तिवृत्तात् शरः तिर्यगलम्बरूपो भवति विमण्डलात् लम्बरूपो न तथा च त्वया बलात् अज्ञानवशात् बलनसूत्रं चेत् विमण्डलमेव स्वीकृतं तदा पूर्वापरवृत्त विमण्डलान्तरं कुत्र त्वया बिम्बीयस्पष्टवलनं साधितं साधितं तु भवृत्तसमवृत्तान्तर्गतं तादृशवलनदानेन कल्पितभवृत्तस्यैव ज्ञानं भवति न हि विमण्डलस्य तेन त्वयुक्तं सर्वं वस्तुतः यत् अयुक्तयुक्तं वर्तते पुनः
मुनिस्वरोक्त सिद्धवलनानयनम यथा कथयति तस्मिन् संबंधे आचार्य कमलाकर भट्टः दृष्ट्वैव मिन्दु परिलेखावधि परिलेख विधाव योग्यम स्पष्टम च पूर्व बलनम हि मुनिस्वरेण उक्त्वेषु सिद्धवलनम निज निज सार्वभौमे अर्थात निज स्वकीय सार्वभौम नाम के ग्रंथे या वासना निगदिता प्रवदामिताश्च अर्थात या वासना आचार्य मुनीश्वरेण उक्तम तस्यापि वर्णनम अत्र आचार्य कमलाकर करोति सपातेन्दु कोटि जिकाचंद्र बाणो क्रमज्योन राशि त्रयज्या विभक्ता हतेन्दो परेश्वंस मौर्व्याप्त चापम लवाद्यम शरीयम भवेद्वालनम तत् कथयति कमलाकर किम श्रृण्वन्तु चंद्रबाणोत्क्रमज्योन नाम चंद्रसरस्य उत्क्रमज्याहीना राशि त्रिज्या नाम अर्थात त्रिज्या कृते सति यत् फलम तेन सपातेन्दु कोटिज्या नाम सपात चंद्रस्य कोटिज्यका विभक्ता कार्य फलम इंदोह चंद्रस्य परेश्वंसः मौर्व्या पर अर्थात इशु अंशः मौर्व्या नाम परमसरज्या हतः गुण्यः आप्तचापम लब्धफलस्य चापम तत् सरीयम नाम सराग्रियम लवाद्यम अंशाद्यम बलनम भवेत् अत्र का युक्तिः वर्तते कथम आचार्य कमलाकर इत्थं कथयति पश्यन्तु तावत् अस्मिन् क्षेत्रे चित्रेस्मिन् अत्र पाच इत्युक्ते सपातेन्दु भुजः वर्तते कोण पवीचम इत्युक्ते पचमितं वर्तते पचस्यमानं केन प्रकारेण वर्तते सपात चंद्रस्य कोटिमितं वर्तते अत्र कवि इत्युक्ते परमशरः वर्तते अतः कोण वी चंग क इत्युक्ते ज्या कोण चंग वी क चेत इदं मानं ज्या कवि इत्यनेन संगुण्य क्वचित् ज्या विभाज्यते तदा शरीयवलनज्या इत्यस्य मानं समायाति तदनन्तरम् अस्मिन् अग्रिमे श्लोके कथयति आचार्य कमलाकरः पाताढ्य चन्द्रानयन दिक्षते साम सरायना कथयति किं सरायनाक्षोद्भववालनानां संस्कार भाग किं कथयति संस्कार भाग जयका विनिघ्नं मानैक्यखण्डं त्रिवजीवयाप्तं संस्कारदिक्कं बलनं स्फुटं स्यात् आनयनं चाक्षजमाद्यरीत्या कार्यम च तत्राक्ष भवम हि बिंबम स्थानीयमेव स्फुट तन्नतांसै यतः सरोत्थम किल बिंब जाता क्षेत्रोद्भवम युक्ति युक्तम निरुक्तम युक्तिस्तु चंद्र किम कथयति यत् युक्तिस्तु चंद्रायनवालनुक्त्या वित्तैव बोध्या शरवालनस्य अत्र वलनस्य चर्चा बारं बारं बालन इत्यनेन शब्देन कृतं वर्तते अतः सरायनाक्षुद्भवनां सर अयन अक्षांशोत्पन्न वलनानां दिक् पाताढ्य चन्द्रानयन दिक्नां सपात चन्द्रः यस्मिन् नयने वर्तते तद्दिक् एव बोध्यः तेषां बलनानां संस्कार भागज्यकया नाम परस्पर संस्करणेन लब्धम अंशस्य ज्या मानैकखण्डं विनिघ्नम् अर्थात् गुणितं त्रिजीवया भाजितं कार्यं तत् संस्कारदिक्कं स्फुट बलनं भवति अत्र आनयनं तु कयोः आनयनं वर्णितं वर्तते आयनम् आक्षजं च आदृत्या एव स्यात् तत्र बिम्बीय स्थानीयम् एव अक्षभवं बलनं हि तत् बिम्बीय स्फुटनतांसै च कार्यं नाम साध्यम् यतो बिम्बजात क्षेत्रोद्भवं नाम बिम्बोत्पन्न क्षेत्रसिद्धं तत् सर्वोत्तम बलनं युक्तयुक्तं निरुक्तम् अर्थात् कथितम् अत्र सरवलनस्य चर्चा सरवल वालनं नाम सरीयवलनस्य युक्तिस्तु चन्द्रानेन वालनोक्तरित्यैव नाम चन्द्रस्य अयनवलनोक्तरित्यैव बोध्यः अत्र किञ्चित् विशेषः वर्तते यथा कथयति आचार्य कमलाकरः श्रृण्वन्तु क्रान्तिमण्डल दिशः समवृतोत्पन्न दिग्भ्य इह यद्दिशि येन अन्तरेण गदितं बलनं तत् तत्तु कर्म विषयं स्फुटसंज्ञं विक्षेपमण्डल दिशः समवृत्त दिग्भ्यो येनान्तरेण तत् एव भवन्ति तद्दिक् तद्वालनं स्फुटतरं शशिपूर्व काणां भेदत्रयात्मक मिनस्य तु तद् विधोक्तम् अर्थात् शृण्वन्तु समवृत्तात् यद्दिशि येनान्तरेण क्रान्तिवृत्तं स्यात् तद्दिक्कं तत्तुल्यं च अस्फुटसंज्ञकं बलनं कथितं वर्तते अत्र रवेः क्रान्तिवृत्ते स्थितत्वात् अर्कविषयपरं तु चन्द्रविषयपरम् इति चन्द्रादीनां स्वस्वाभिमण्डले स्थितत्वात् समवृत्ताद्य दिशि येनान्तरेण तद्विमण्डलं तद्दिक्कं स्फुटतरं बलनं भेदत्रयात्मकम् अर्थात् आक्सिजम् आयनं शरञ्चेति गेयम् अत्र अनेन प्रकारेण अत्र विशेषेण वर्णितं वर्तते परिलेखविषये आचार्य कमलाकर कथयति यत् किं समस्थले संस्कृतबिन्दुतो यद् ग्राह्यग्रहस्य स्पष्टवपुर्दलेन मानैकखण्डेन च वृत्तमेव अभिन्नकेन्द्रं कृतदिग्युतं तत् बाह्योत्तरवृत्ते बलनं जिकावत् प्राक्चिन्नतः स्पर्शभवं हिमांसो सव्यापसव्यं खलु याम्य सौम्यं मोक्षं तथा पश्चिमतश्च देयम्
पुनः अग्रिमे पंक्तौ कथयति रवे स्तुते स्पार्शक मोक्षके ही क्रमात् परासेन्द्र दिगंकतोथ इन्दो शरासा विपरीत दिक्को माध्यम रवेत्त क्षरदिक् एव। अनेन प्रकारेण अस्मिन्नेव श्लोके अर्थात बहु श्लोकानुरोधेन अत्र अन्तिमे पंक्तौ कथयति किम् यत विद्वांसैः यथा अर्थात अनेन प्रकारेण पूर्वोक्त प्रकारेण छेदकस्य निर्माणं कुर्यात्। अस्मिन्नेव अनेन प्रकारेण छेदकस्य निर्माणं वा छेदकस्य निर्माणः वस्तुतः जनाः कुर्वन्ति। अत्र कोपपत्तिः वर्तते, का युक्तिः वर्तते, अत्र युक्तिरपि पाठेस्मिन् दत्तमस्ति, अवधानतया शृण्वन्तु। अत्र दिङ्मात्र निर्देशेन अत्र व अस्मिन् चित्रे इत्र बिन्दुमेकं वर्तते, अ च ट क अर्थात् ग्राह्यबिम्बव्यासार्धेन उत्पादितं वृत्तं वर्तते, व पु इत्युक्ते मानक्यार्थं वर्तते, पु अपद इत्युक्ते मानक्यार्थवृत्तं वर्तते। यत् आकाशे सकलं बिम्बादृश्यं समकालाकारम् अवलोक्यते अतः समायां भूमौ परिलेखः क्रियते। अतः भूमौ परिलेखस्य अनेन प्रकारेण परिलेखं विधाय ग्रहाणां दर्शनम् आकाशे सरलतया सम्भवति। अतः अत्र अद्यावधि वा अस्मिन् प्रसङ्गे कमलाकरः छेद्यकनिर्माणस्य का विधिः वर्तते इत्यस्य वर्णनं करोति। वस्तुतः पाठस्यास्य सारांशरूपेण अध्ययनस्य इच्छा वर्तते तदा शृण्वन्तु, अर्थात् का वर्तते सारांशिका। ग्रहणम् आच्छादनम् इति परिभाषया ग्रहणं द्विधा भवति, एकं सूर्यग्रहणं, द्वितीयं चन्द्रग्रहणम्। अस्मिन् पाठे न सूर्यग्रहणस्य परिलेखस्वरूपम् ज्ञानं भविष्यति। सूर्यग्रहणकाले घटित घटनाक्रमस्य तादृशमानचित्रं निर्धारणे रविचन्द्रयोः बिम्बे चन्द्रसरः स्फुटवलनस्य आवश्यकता भवति इति ज्ञायते। अस्य पाठस्य अध्ययने रविग्रहणस्य परिलेखनिर्माणे दक्षता आगमिष्यति इति। तदनन्तरं परिलेखनिर्माणे प्राधान्येन यदायन आक्षवलनयोः मुख्याङ्गत्वेन आवश्यकता भवति तस्य ज्ञानं सारल्येन जातमस्ति। सरवलनयोः सकाशादेव रविग्रहणस्य स्पर्शमोक्षौ परिलेखे सारल्येन प्रदर्शितुं शक्यते इत्यनेन प्रकारेण पाठस्यास्य अत्रैव परिपूर्तिः भवति इत्युक्त्वा प्रणमामि, विरमामि। जयतु संस्कृतं, जयतु भारतम्।